षट्षष्टितमं दशकं 66 गोपीजन आह्लादनम्। उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपि ताजघात वाममिव। गगनगतं मुनिनिवहं श्रावयितुं जगिथ कुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपां वाणीं येणीदृशः परं दीनाः मामा करुणा सिन्धु परित्यजेति अतिचरं विलेपुस्ताः। तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुम्। चन्द्रकरस्यन्दलसत् सुन्दरयमुनातटान्तवीथीषु गोपीजनोक्तरीयैः आपादितसंस्तरोऽन्यशीदस्त्वम्। सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वं मङ्गनालोकम् आकुलीचकृषे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवशः वान्तानां कान्तसुभ्रुवामददाः। कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुतत्वां त्रिजगत् सुन्दरम् उपगूह्य नन्दिता बालाः। विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधातुङ्गपयोधर साधु परिरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।